मूकपञ्चशती आर्याशतकं श्लोकास् 51 to 60। अतिकाञ्चीकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयम् असमशरद्रोहिजीवनोपायैः। नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्ची इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी। सम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्। अनुमितकुचकाठिन्याम् अधिवक्षपीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधशिराम्। ऐक्षिषि पाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्ची निगमवाचसां सिद्धान्तं शूलपाणिशुद्धान्तम्। आहितविलासभङ्गे आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूरितिम् आद्रिये विद्याम्। मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यक्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी। पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे। परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पित पदशिल्पां त्वां नमामि कामाक्षी। आदिक्षान् मम गुरुराडे आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगताम्।